इदं विष्णुर्वि चक्रामे त्रेधानि दधे पदम् समूढमस्य वाग्गुसुरे स्वाहा। वंशी विभूषितकरान्नवनीरदाभात् पीताम्बरादरुणबिम्बफलाधरोष्ठात् पूर्णेन्दुसुन्दरमुखादरविन्दनेत्रात् कृष्णात् परं किं वितत्त्वमहं न जाने। बर्हापीडं नटवरवपुः कर्णयोः कर्णिकारं बिभ्रद्वासः कनककपिशं वैजयन्तीं च मालां रन्ध्रान् वेणोरधरसुधया पूरयन् गोपवृन्दैः वृन्दारण्यं स्वपदरमणं प्राविशद्गीतकीर्तिः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। प्रातः पूजनार्थे गन्धाक्षतपुष्पैः सम्पूज्य अधधूपः वनस्पतिरसोद्भूतो गन्धाढ्यो गन्धोत्तमः आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपमाघ्रापयामि। साज्जञ्जवर्ति संयुक्तं वह्निना योजितं मया दीपं गृहाण देवेश त्रैलोक्यतिमिरापः। दीपं दर्शयामि। दीपानान्तरेण उपहारनैवेद्यं निवेदयामि। चतुरस्रमण्डलं कृत्वा तदुपरि नैवेद्यपात्रं निधाय गायत्रीमन्त्रेण पात्रान् प्रोक्षयेत। धेनुमुद्रां प्रदर्शयेत। सत्यं त्वर्देन परिहिञ्जामि। नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पानीयं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। करोद्वर्धनार्थे चन्दनं समर्पयामि। अथ मङ्गल आरार्तिक्यदीपं दर्शयामि। शिर्डी माझे पंढरपूर साई बाबा रमावर बाबा रमावर साई बाबा रमावर शुद्ध भक्ती चंद्रभागा बाबू पुंडलिक जागा पुंडलिक जागा बाबू पुंडलिक जागा याहो याहो अवघे जन करू बाबांसी वंदन साई सी वंदन करू बाबांसी वंदन करू म्हणे बाबा साई दाव पाव माझे आई पाव माझे आई दाव पाव। ओं श्रीमहागणाधिपतये नमः। ओं श्रीमात्रे नमः। ओं श्रीमहागणपते नमः। श्रीमात्रे नमः। देवाय नमः। श्री महालक्ष्मी श्री महाविष्णवे नमः। ब्रह्म विष्णु महेश स्वरूप श्री दत्तात्रेय नमः। श्री दत्ता शरण मम। श्री पाण्डुरङ्गाय नमः। श्री पाण्डुरङ्गा शरण मम। ओं ओं श्री षण्मुखनाथाय शरण मम। ओं आञ्जनेयाय नमो नमः। आञ्जनेय महावीरं ब्रह्म विष्णु शिवात्मकतरणार्कब्रह्मशान्तरामदूत नमाम्यहं। श्री विश्वावसनाम संवत्सरे दक्षिणायने शरत् ऋतौ आश्वयुजमासे बहुलपक्षे शुभवासरे रविवारे आदिवारे रविवारे शुभवार शुभनक्षत्र शुभतिथौ प्रातःकालः सद्गुरु साईनाथ मम। श्री गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्री ओं श्री गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्री साईनाथ गुरुवे नमः। गुरुवे सर्वलोकानां विषये भवरोगिणां निधये सर्वविद्यानां श्री मेध दक्षिणामूर्तये नमो नमः। सद्गुरु साईनाथ महाराज की जय। साई बाबा की जय।